ग्रहं सर्वात्मना त्याज्यं तच्चेत् त्यक्तुं न शक्यते। कृष्णार्थं तत्प्रयुञ्जीत कृष्णो नर्थस्य मोचक। संगः सर्वात्मना त्याज्य स चेत् त्यक्तुं न शक्यते। सतद्भिः सह कर्तव्यः सन्तत्सङ्गस्य भेषजम्। अनुकूले कलत्रादौ विष्णोः कार्याणि कारयेत्। उदासीने स्वयं कुर्यात् प्रतिकूले ग्रहं त्यजेत्। त्यागे दूषणं नास्ति यतः कृष्ण बहिर्मुखा। अनुकूलस्य संकल्पः प्रतिकूलस्य वर्जनं। करिष्यतीति विश्वासो भर्तृत्वे वर्णं तथा। आत्मनैवेद्यकार्पण्ये षड्विधा शरणागति। इति श्रीमद्वल्लभाचार्य कृता पंचश्लोकी समाप्ता। अधुना तु कलौ सर्वे विरुद्धाचार तत्परा। स्वाध्यायादिक्रियाहीना तथाचार पराङ्मुखा। क्रियमाणं तथाचारं विधिहीनं प्रकुर्वते। विक्षिप्तमनसो भ्रान्ता जिह्वोपस्थपरायणा। प्राप्त्यप्राया स्वतो दुष्टा तत्र धर्मः कथं भवेत्। षड्भिः सम्पद्यते धर्म ते दुर्लभतरा कलौ। अथापि धर्ममार्गेण स्थित्वा कृष्णं भजेत् सदा। श्रीभागवतमार्गेण स कथञ्चित् करिष्यति। अत्रापि वेदनिन्दायाम् अधर्मकरणात् तथा। नरकेन भवेत् पातः किन्तु हीनेषु जायते। पूर्वसंस्कारतस्तत्र भजन्मुच्येत जन्मभिः। अत्यन्ताभिनिवेशश्चेत् संसारे न भवेत् सदा। एतावन्मार्गताप्यस्ति मार्गेऽस्मिन्मुरवैरिण। सर्वत्यागेनन्यभावे कृष्णमात्रैकमानसे। सायुज्यं कृष्णदेवेन शीघ्रमेव ध्रुवं फलम्। एतादृशस्तु पुरुषः कोटिष्वपि सुदुर्लभ। यो दारागारपुत्राप्तान् प्राणान् वित्तमिमं परम्। हित्वा कृष्णे परं भावं गतः प्रेमः प्लुतः सदा। विशिष्टरूपं वेदार्थ फलं प्रेम च साधनम्। तत्साधनं नवविधा भक्तिस्तत्प्रतिपादिका। गीता संक्षेपतस्तस्या वक्ता स्वयमभूद्धरी। तद्विस्तारो भागवतं सर्वनिर्णयपूर्वकं। व्यासः समाधिना सर्वम् आह कृष्णोक्तिमादित। मार्गोऽयं सर्वमार्गाणाम् उत्तमः परिकीर्तित। यस्मिन् पातभयं नास्ति मोचकः सर्वथा यत। वर्णाश्रमवतां धर्मे मुख्ये नष्टे छलेन तु। क्रियमाणेन धर्मस्यात् अतस्तस्मान्न मोचनम्। बुद्धिमानादरं तस्मिन् छले साध्येऽपि दुःखच। त्यक्त्वा मार्गं ध्रुवफले भक्तिमार्गे समाविशेत्। विरुद्धकरणं नास्ति प्रक्रिया न विरुध्यते। कल्पितैरेव बाधः स्यात् अवोचामप्रमाणताम्। सर्वथा चेद्धरिकृपा न भविष्यति यस्य हि। तस्य सर्वमशक्यं स्यात् मार्गेऽस्मिन् सुतरामपि। कृपायुक्तस्य तु यथा सिद्धेत् कारणमुच्यते। कृष्णसेवा परं वीक्ष्य सम्भादिरहितं नरम्। श्रीभागवत तत्त्वज्ञं भजेत् जिज्ञासुरादरात्। तदभावे स्वयं वापि मूर्तिं कृत्वा हरे क्वचित्। परिचर्यां सदा कुर्यात् तद्रूपं तत्र च स्थितम्। साकारव्यापकत्वाच्च मन्त्रस्यापि विधानत। श्रीकृष्णं पूजयेद्भक्त्या यथा लब्धोपचारकै। यथा सुन्दरतां याति वस्त्रैराभरणैरपि।
अलङ्कुर्वीत सप्रेम तथा स्थानपुरस्सरम् कार्यादिरनुकूलश्चेत् कारयेत् भगवत्क्रियाम् उदासीने स्वयं कुर्यात् प्रतिकूले ग्रहं त्यजेत् तत्यागे दूषणं नास्ति यतो विष्णुपराङ्मुखा सर्वथा वृत्तिहीनश्चेत् एकयामं हरौ नयेत् पठेच्च नियमं कृत्वा श्रीभागवतमादरात् सर्वं सहेत परुषं सर्वेषां कृष्णभावनात् वैराग्यं परितोषं च सर्वथा न परित्यजेत् एतद्देहावसाने तु कृतार्थस्यान्न संशय इति निश्चित्य मनसा कृष्णं परिचरेत् सदा सर्वापेक्षां परित्यज्य दृढं कृत्वा मनस्थिरं दृढविश्वासतो युक्त्या यथा सिद्धेत् तथा चरेत् वृथालापक्रियाध्यानं त्यजेत् यद्यदिष्टतमं लोके यच्चापि प्रियमात्मना येन स्यान्निर्वृतिश्चित्ते तत्कृष्णे साधयेत् ध्रुवम् स्वयं परिचरेत् भक्त्या वस्त्रप्रक्षालनादिभिः एककालं द्विकालं वा त्रिकालं वापि पूजयेत् स्वधर्माचरणं शक्त्या विधर्माच्च निवर्तनम् इन्द्रियाश्वविनिग्रहः सर्वथा न त्यजेत् त्रयम् एतद्विरोधी यत्किञ्चित् तत्तु शीघ्रं परित्यजेत् धर्मादीनां तथा चास्य तारतम्यं विचारयन् यथा यथा हरिः कृष्णो मनस्याविशते निजे तथा तथा साधनेषु परिनिष्ठा विवर्धते कृष्णे सर्वात्मके नित्यं सर्वथा दीनभावना अहङ्कारं न कुर्वीत नानापेक्षां विवर्जयेत् सर्वथा तद्गुणालापं नामोच्चारणमेव वा सभायामपि कुर्वीत निर्भयो निःस्पृहस्तत साधनं परमेतद्धि श्रीभागवतमादरात् पठनीयं प्रयत्नेन निर्हेतुकमदम्भत शङ्खचक्रादिकं धार्यं मृदा पूजाङ्गमेव तत् तुलसीकाष्ठजामाला तिलकं लिङ्गमेव तत् एकादश्युपवासादि कर्तव्यं वेदवर्जितं तथा कृष्णाष्टमी चापि सप्तमी वेदवर्जिता अन्यान्यपि तथा कुर्यात् उत्सवो यत्र वैहरे एतत्सर्वं प्रयत्नेन गृहस्थस्य प्रकीर्तितम् अन्येषां सम्भवेतु स्यात् यतेः पर्यटनं वरम् विक्षेपादथवा शक्त्या प्रतिबन्धादपि क्वचित् अत्याग्रहप्रवेशे वा परपीडादिसम्भवे तीर्थपर्यटनं श्रेष्ठं सर्वेषां वर्णिनां तथा यज्ञातीर्थानि च पुनः समानी हरिणा कृता अतस्तेष्वप्रतिग्राही तद्दिनान्नादिकस्य हि अतस्त्रपः पठेन्नित्यं नामानि च कृतानि च एकाकी निःस्पृहश्चान्त पर्यटेत् कृष्णतत्पर देहपातनपर्यन्तम् अव्यग्रात्मा सदा गति उत्तमोत्तममेतद्धि पूर्वमुत्तममीरितम् ग्रहं सर्वात्मना त्याज्यं तच्चेत्यक्तुं न शक्यते कृष्णार्थं सन्नियुञ्जीत कृष्णः संसारमोचक धनं सर्वात्मना त्याज्यं तच्चेत्यक्तुं न शक्यते कृष्णार्थं तत्प्रयुञ्जीत कृष्णोऽनर्थस्य वारक अथवा सर्वदा शास्त्रं श्रीभागवतमादरात् पठनीयं प्रयत्नेन सर्वहेतुविवर्जितम् वृत्त्यर्थं नैव युञ्जीत प्राणैः कण्ठगतैरपि भवेयथैव स्यात् तथा निर्वाहमाचरेत् त्रयाणां येन केनापि
भजन् कृष्णमवाप्नुयात् जगन्नाथे विठ्ठले च श्रीरङ्गे वेङ्कटे तथा यत्र पूजा प्रवाहः स्यात् तत्र तिष्ठेत तत्पर एतन्मार्गद्वयं प्रोक्तं रतिसाधनसंयुतम् इति श्रीमद्वल्लभाचार्य विरचिते श्रीमद्भागवत तत्त्वदीपे सर्वनिर्णयान्तर्गते साधन प्रकरणं संपूर्णं यदा बहिर्मुखा यूयं भविष्यथ कथंचन तदा कालप्रवाहस्ता देहचित्तादयोऽप्युत सर्वथा भक्षयिष्यन्ति युष्मानिति मतिर्मम न लौकिकप्रभुः कृष्णो मनुते नैव लौकिकम् भावस्तत्राप्यस्मदीय सर्वस्वश्चैहिकश्च स परलोकश्च तेनायम् सर्वभावेन सर्वथा सेव्यस्य एव गोपीश विधास्यत्यखिलं हिना इति श्रीमद्वल्लभाचार्य शिक्षापद्यानि समाप्तानि।